चतुर्थः पाठः मधुपस्नेहः। चित्रे किं किम् अस्ति वदतु। चटकस्य नीडे अण्डानां चित्रं रचयतु, वर्णेन लेपयतु च। पाठप्रवेशनात् पूर्वं नीहारः इति प्रवर्तनपुस्तके दत्तम् आदिमं प्रवर्तनद्वयं करणीयम्। सर्वे कथां श्रोतुम् इच्छन्ति खलु। पञ्चतन्त्रात् समाकलितात् एकां कथां चित्रकथारूपेण पठामः। मधुपस्नेहः। चपलः कलभः नीडं नाशयति। चटका साहाय्यं पृच्छति। मधुपः दशति। नेत्रं प्रक्षालनीयं। कलभः धावति। गर्तसमीपं भेकः क्रोशति। कलभः गर्ते पतति। माता रक्षति।